तथा शिशुपालवधे प्रथमे सर्गे 31 पद्यम्। इति ब्रुवन्तं तमुवाच सौव्रती न वाच्यमित्थं पुरुषोत्तमत्वया त्वमेव साक्षात् करणीय इत्यतः किमस्ति कार्यं गुरुयोगिनामपि। पदच्छेदः। इति ब्रुवन्तं तम् उवाच सः व्रती न वाच्यम् इत्थं पुरुषोत्तम त्वया त्वम् एव साक्षात् करणीयः इति अतः किम् अस्ति कार्यं गुरु योगिनाम् अपि। इति ब्रुवन्तम् अनेन प्रकारेण इति अनेन प्रकारेण ब्रुवन्तं कथयन्तं तत्र प्रागुक्तं खलु गतस्पृहोऽप्यागमन प्रयोजनं वदेति वक्तुं व्यवसीयते यया इत्यादिकम् उक्तं। तन्नाम तव त्वं गतस्पृहः तव एवं मादृशान् प्रति आगमने प्रयोजनं किमपि वस्तुतः नास्ति, तथापि मया इदानीं वक्तव्यमेव आपतितम् इति यदुच्यते। अयं प्रश्नः एव इदानीं निरवकाशः, यतः गतस्पृहः इति कृत्वा भवतः अत्र आगमने किमपि प्रयोजनमहं न पश्यामि इति कृष्णः यद्ब्रवीति, एवञ्च अन्येपि ये विषयाः प्रागुक्ताः तान् अंशान् प्रति नारदः इदानीम् एवम् उत्तरयति। इति ब्रुवन्तम् अनेन प्रकारेण ब्रुवन्तं कथयन्तं तं कृष्णं सः व्रती मुनिः व्रतम् अस्य अस्ति इति व्रती मुनिः एवम् उवाच वक्ष्यमाणप्रकारेण उवाच अब्रवीत्। किमिति उवाच? हे पुरुषोत्तम त्वया इत्थं न वाच्यं भवता हे पुरुषश्रेष्ठ त्वया भवता इत्थम् एवं न वाच्यं न वक्तव्यं। नाम एवं कथनं न युज्यते। तन्नाम भवान् निस्पृहः अत्र आगमन प्रयोजनं किमपि अहं न पश्यामि इत्यादिकं यदुक्तं भवता इदं न युज्यते, इत्थं भवता न वाच्यं। किमर्थं? यदि गतस्पृहस्य कापि स्पृहा न भवति इति भवता कथ्यते तर्हि तदयुक्तं। मुनीनाम् अहं मुनिः अस्मि, अहं गतस्पृहः अस्मि, अतः मम स्पृहा कापि नाम इच्छा कापि नास्ति इति भवता उच्यते, तर्हि तदयुक्तं। किमर्थं? त्वमेव साक्षात् करणीयः इत्यतः गुरुकार्यं योगिनामपि किमस्ति? इदानीं योगिनः तपसि आत्मानं प्रवर्तयन्ति। किमर्थं? योगिनामपि किञ्चित् प्रयोजनमस्ति। योगिनः एतावत् योगमार्गेण यद्वा योगमार्गस्थिताः तेषामपि किञ्चित् प्रयोजनं वर्तते। किं तत् प्रयोजनं? त्वमेव साक्षात् करणीयः। तत्रापि अत्र नारदः किं वदति? साक्षात् करणीयः। यत् ये योगिनः वर्तन्ते तेषाम् अपि त्वमेव साक्षात् करणीयः इत्यतः गुरुकार्यं किं वर्तते? त्वम् आदिनारायणरूपः त्वं साक्षात् करणीयः, प्रत्यक्षीकर्तव्यः इत्यस्मात् अन्यत् गुरु महत् कार्यं किं वर्तते? किमपि नास्ति। अतः इदानीं यत् भवता उच्यते मम अत्र आगमने किमपि प्रयोजनं नास्ति, मम आगमनेन भवान् धन्यः इत्यादिकं भवान् वदति। एवं खलु? इदानीं कृष्णः किम् अब्रवीत्? नारदस्य आगमनेन अहं धन्यः इति कृष्णः ब्रवीति। इदानीं नारदः किं वदति? वस्तुतः योगिनः अपि कं प्राप्तुं तपश्चरन्ति? आदिनारायणम् अथवा किं कृष्णं, कृष्णो नाम महाविष्णुः इति तत्र अस्ति खलु। तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः इत्यादिकाः मन्त्राः अपि वर्तन्ते। एवञ्च तत् परमं पदं प्राप्तुं, भवत्सन्निधिरूपं परमं पदं प्राप्तुं योगिनः अपि तपश्चरन्ति। इदानीं तावत् अतः भवत्प्राप्तिरेव अथवा भवद्दर्शनमेव तेषां योगिनां तस्य योगस्य यद्वा तस्य तपसः
प्रयोजनं तस्मात् प्रयोजनान्तरप्रश्नावकाशः अस्त्येव प्रयोजनान्तरप्रश्नावकाशः नास्त्येव अतः एतत् सप्रयोजनं तन्नाम योगिनां तपश्चर्यादिकमपि सप्रयोजनं तत् प्रयोजनमपि भवद्दर्शनमेव तस्मात् प्रयोजनान्तरप्रश्नावकाशः नास्ति इति भावः इत्यर्थः अतः निस्पृहस्य अपि अत्र प्रयोजनम् अस्ति इति उक्तं भवति निस्पृहस्य अत्र आगमनप्रयोजनं नास्ति इति यदुक्तं तत् असङ्गतमेव इति अत्र कथितं पुनः पश्यन्तु इति ब्रुवन्तम् अनेन प्रकारेण कथयन्तं तं कृष्णं सः व्रती सः मुनिः उवाच अब्रवीत् किमित्यब्रवीत् अग्रे वक्ष्यमाणम् उवाच इति अस्माभिः वक्तव्यं वक्ष्यमाणम् अब्रवीत् हे पुरुषोत्तम हे पुरुषश्रेष्ठ त्वया भवता इत्थं न वाच्यम् एवं न वक्तव्यम् निस्पृहस्य गतस्पृहोऽपि इत्यादि यदुक्तं तत् न वक्तव्यं तथा न वक्तव्यम् किमर्थं त्वमेव साक्षात् करणीयः योगिनाम् अपि योगमार्गस्थितानाम् अपि त्वमेव साक्षात् करणीयः त्वमेव प्रत्यक्षीकर्तव्यः इत्यतः इत्यस्मात् अन्यत् गुरु महत् कार्यं किमस्ति कर्तव्यं किं वर्तते किमपि नास्ति इति उक्तं भवति पुनः अन्वयानुसारमर्थं पुनः कथयामि इति अनेन प्रकारेण ब्रुवन्तं कथयन्तं सः व्रती सः मुनिः नारदः उवाच वक्ष्यमाणप्रकारेण अब्रवीत् हे पुरुषोत्तम हे पुरुषश्रेष्ठ त्वया भवतः इत्थं न वाच्यम् अनेन प्रकारेण एवं न वक्तव्यम् त्वमेव योगिनाम् अपि योगमार्गस्थितानाम् अपि त्वमेव भवान् एव साक्षात् करणीयः साक्षात् कर्तव्यः प्रत्यक्षं द्रष्टव्यः प्रत्यक्षीकर्तव्यः इत्यतः इत्यस्मादपि गुरुकार्यं महत् किमस्ति किं वा वर्तते न किञ्चित् वर्तते तस्मात् इदं यदुक्तं भवता तत् न युज्यते इति अभिप्रायः अधुना मल्लिनाथं पश्यामः इति ब्रुवन्तम् इति अव्ययम् अनेन प्रकारेण इति अर्थः ब्रुवन्तं ब्रूञ् व्यक्तायां वाचि इति धातोः शत्रन्तात् द्वितीयाविभक्तौ एकवचने रूपम् अस्य धातोः शत्रन्तस्य द्वितीयाविभक्तौ मध्य एकवचने रूपं ब्रुवन् ब्रुवन्तौ ब्रुवन्तः ब्रूञ् व्यक्तायां वाचि तं हरिं सः व्रती व्रतम् अस्य अस्ति इति व्रती व्रतिन् इति प्रातिपदिकं व्रती व्रतिनो व्रतिनः व्रतम् अस्य अस्ति इति व्रती व्रतिन् इति प्रातिपदिकम् अत इनि ठनु इति सूत्रेण यथा धनी इत्यादिकानि रूपाणि भवन्ति तद्वत् इदमपि अत इनि ठनु इति सूत्रेण इनि प्रत्ययः मुनिः उवाच उवाच इति वच परिभाषणे इति धातोः लिट्लकारे रूपं यद्वा ब्रूञ् व्यक्तायां वाचि इत्यस्यापि धातोः इदमेव भवति लिट्लकारे उवाच ऊचतुः ऊचुः इत्यादीनि रूपाणि भवन्ति किमिति हे पुरुषोत्तम पुरुषेषु श्रेष्ठ न निर्धारणे इति षष्ठी समास प्रतिषेधः अधुना तत्र हे पुरुषोत्तम इति वर्तते प्रयोगः अत्र इदानीं पुरुषाणाम् उत्तमः इति वक्तव्यं वा पुरुषेषु उत्तमः इति वक्तव्यं वा इति जिज्ञासा अत्र मल्लिनाथः विवृणोति पुरुषेषु श्रेष्ठ उत्तमशब्दस्य श्रेष्ठ इत्यर्थः पुरुषाणां श्रेष्ठः इति मल्लिनाथः न वदति पुरुषेषु श्रेष्ठ इति वदति किमर्थं न निर्धारणे इति षष्ठी समास प्रतिषेधः अत्र षष्ठी तत्पुरुष समासः कर्तुं न शक्यः यद्यपि षष्ठी इति सूत्रेण षष्ठी तत्पुरुष समासः विधीयते पुरुषाणाम् उत्तमः पुरुषोत्तमः इति कर्तुं शक्यः षष्ठी इति सूत्रेण समासः विहितः परन्तु न निर्धारणे इति किञ्चित् सूत्रं वर्तते निर्धारणे या षष्ठी तदन्तं सुबन्तेन सह न समस्यते इति अभिप्रायः निर्धारणार्थे या षष्ठी
यदि षष्ठ्यन्तं समर्थेन सुबन्तेन सह समस्यते। राज्ञः पुरुषः राजपुरुषः, गुरोः कुलं गुरुकुलम्, एवं बहूनि उदाहरणानि लभ्यन्ते षष्ठी तत्पुरुषसमासस्य। परन्तु यदि एषा षष्ठी निर्धारणार्थे विहिता, इदानीं षष्ठीविभक्तिः बहुषु अर्थेषु भवति। सम्बन्धसामान्ये षष्ठी भवति, एवं खलु। राज्ञः पुरुषः इत्यत्र सम्बन्धसामान्ये षष्ठी, ब्रह्मणसृष्टिः इत्यत्र कर्मणः षष्ठी, क्षम्यतां कर्तुः षष्ठी, जगतः सृष्टिः इत्यत्र जगतः इत्यत्र कर्मणः षष्ठीविभक्तिः, तत्र सम्बन्धसामान्ये षष्ठी न। एवं षष्ठीविभक्तिः बहुषु अर्थेषु विहिता वर्तते, बहुषु प्रसङ्गेषु। तेषु अन्यतमः वर्तते प्रसङ्गः यत् निर्धारणे यदि षष्ठीविभक्तिः, तत्र निर्धारणार्थेपि षष्ठीविभक्तिः विहिता वर्तते। यथा यतश्च निर्धारणे इति सूत्रम्। यतश्च निर्धारणं जातिगुणक्रियासंज्ञाभिः एकदेशस्य पृथक्करणम्। इदानीं समुदाये बहवः अवयवाः भवन्ति, तत्र समुदायगतं कञ्चित् पदार्थं तस्मात् समुदायात् केनचित् गुणविशेषेण यदा वयं पृथक् कुर्मः, तत् पृथक्करणं निर्धारणम् इति उच्यते। उदाहरणार्थं पाण्डवाः, पञ्चपाण्डवाः सन्ति। पाण्डवेषु युधिष्ठिरः ज्येष्ठः, युधिष्ठिरः पाण्डवेषु ज्येष्ठः, युधिष्ठिरः पाण्डवानां ज्येष्ठः। इदानीं पाण्डवाः पञ्च वर्तन्ते, तेषु युधिष्ठिरः ज्येष्ठत्वरूपं गुणमादाय, तत्र इदम् उक्तमस्ति, जातिगुणक्रियासंज्ञाभिः इति उक्तं वर्तते। ज्येष्ठत्वरूपं गुणमादाय युधिष्ठिरः इदानीं तस्मात् पाण्डवरूपसमुदायात् अस्माभिः पृथक् कृतः, एवं खलु। तस्मात् एवं पृथक्करण समुदायात् एकदेशस्य पृथक्करणं निर्धारणम्। संक्षेपेण समुदायात् एकदेशस्य पृथक्करणं निर्धारणमिति वक्तुं शक्यते। पृथक्करणे कश्चित् मानदण्डः भवेत् खलु, तत् जातिगुणक्रियासंज्ञाभिः इत्युच्यते। जात्या पृथक्करणं शक्यते, गुणेन पृथक्करणं शक्यते, क्रियया पृथक्करणं शक्यते। गच्छत्सु धावन् श्रेष्ठः इति किञ्चित् तत्र उदाहरणं, क्रियानिमित्तेन पृथक्करणम्। एवं संज्ञानिमित्तेन पृथक्करणमपि भवितुमर्हति। एवञ्च तस्मिन् यतश्च निर्धारणमिति सूत्रेण निर्धारणेऽर्थे षष्ठी सप्तमी च उभे अपि विभक्ति विहिते विद्येते, यतश्च निर्धारणमिति सूत्रेण। एवञ्च युधिष्ठिरः पाण्डवानां ज्येष्ठः, युधिष्ठिरः पाण्डवेषु ज्येष्ठः, उभयथापि वक्तुं शक्यते। तर्हि निर्धारणे षष्ठी सप्तम्यौ द्वे अपि विहिते विद्येते, द्वे विभक्ति विहिते विद्येते। तर्हि पुरुषाणाम् अत्र किम् उक्तं? कृष्णः पुरुषाणाम् उत्तमः। पुरुषाः ये वर्तन्ते तेषु श्रेष्ठः कः? अयं कृष्णः। तर्हि कृष्णः पुरुषाणाम् उत्तमः। पुरुषाः इति यः समुदायः तदेकदेशः कृष्णः पृथक् कृतः गुणेन हेतुना। एवञ्च अत्र निर्धारणे षष्ठी सप्तम्यौ द्वे अपि विभक्ति भवतः। यदि अहं पुरुषोत्तमशब्दं समासमकृत्वा यदि लिखामि अथवा पठामि, तदानीं पुरुषाणाम् उत्तमः, कृष्णः पुरुषाणाम् उत्तमः, कृष्णः पुरुषेषु उत्तमः इति वक्तुं शक्यते। समासे तु पुरुषाणाम् उत्तमः यदि विवक्षा क्रियते, इदानीं षष्ठीविभक्त्यन्तं पदं स्वीकृत्य निर्धारणे षष्ठीविभक्तिम् अङ्गीकृत्य पुरुषाणाम् उत्तमः इति यदा अहं प्रयुञ्जे, तदानीम् अनयोरुभयोः समासः न भवति। षष्ठी इति सूत्रेण प्राप्तं समासं न निर्धारणे इति सूत्रं निषेधति। तस्मात् पुरुषाणाम् उत्तमः इति चेत् समासः न भवति, पुरुषाणाम् उत्तमः इत्येव प्रयोगः कर्तव्यः। यद्यहं पुरुषेषु उत्तमः इति वदामि, तदानीं न निर्धारणे इति निषेधः षष्ठी इत्यनेन सूत्रेण प्राप्तं समासमेव निषेधति, न तु सप्तमी शौण्डैः इति सूत्रेण प्राप्तं समासम्। तस्मात् हेतोः
सप्तमी शौण्डेः इति सूत्रेण प्राप्तं सप्तमी तत्पुरुषसमासं निषेद्धुं न निर्धारणमिति सूत्रं न समर्थम्। तस्मात् तत्र अयं निषेधः न प्रसजति। पुरुषेषु उत्तमः पुरुषोत्तमः इति कर्तुं शक्यते। अतः पुरुषश्रेष्ठः पुरुषोत्तमः नरोत्तमः नरश्रेष्ठः इत्यादिकाः प्रयोगाः यत्र भवन्ति तदानीं सप्तमी तत्पुरुषः एव कर्तव्यः, षष्ठी तत्पुरुषः न कर्तव्यः। निर्धारणे यदि षष्ठी भवति तर्हि षष्ठी तत्पुरुषः तत्र इति अत्र मल्लिनाथः विवृतवान्। तस्मात् हे पुरुषोत्तम पुरुषेषु श्रेष्ठ न निर्धारणीति षष्ठीतमास प्रतिषेधः। त्वया इत्थं गतस्पृहोऽप्यागम आगमन प्रयोजनम् इति प्राक् पद्ये यदुक्तं तथा न वाच्यं न वक्तव्यम्। क्वच परिभाषणे इति धातोः ण्यत् प्रत्ययः ऋहलोर् ण्यत् इति सूत्रं। ण्यत् प्रत्यये सति या इत्यवशिष्यते। वच् या ण्यत् प्रत्ययः णित् अत उपधाया इति सूत्रेण वृद्धौ सत्यां वाच् या वाच्य इति भवति वाच्यम्। निस्पृहस्याप्यत्र प्रयोजनसम्भवादिति भावः। किमर्थम् एवं गतस्पृहोऽप्यागमनप्रयोजनं वदेति यत् उक्तं तत् न युज्यते। किमर्थं निस्पृहस्यापि प्रयोजनं वर्तते इति। निस्पृहाणां किमपि प्रयोजनं नास्ति इति नार्थः। निस्पृहाणामपि किञ्चित् प्रयोजनं वर्तते। किं तत् प्रयोजनं तदेव आह। तत् प्रयोजनं किमिति उत्तरार्धेन उक्तम्। योगिनामपि त्वमेव साक्षात् करणीयः। योगः येषाम् अस्ति इति योगिनः। योगिन् इति प्रातिपदिकं। योगी योगिनौ योगिनः तेषां योगिनाम्। एवञ्च योगिनामपि त्वमेव साक्षात् करणीयः त्वमेव साक्षात् कर्तव्यः प्रत्यक्षीकर्तव्यः इत्यतः इत्यस्मात् अन्यत् गुरु कार्यं किमपि किमस्ति अन्यत् गुरुकार्यं किमस्ति न किञ्चिदित्यर्थः। प्रागपि उक्तमासीत् यदा तावत् उत्तरं निश्चितं भवति तदानीं प्रश्नरूपेणैव वयं वाक्यं प्रयुञ्ज्महे। उत्तरं स्वतः सिद्धमिति भावः। तस्मादपि श्रेष्ठः गुरुः को वा प्राप्तुं शक्यः इति कदा इति उच्यते। अभिप्रायः कः स एव प्राप्तुं शक्यः श्रेष्ठः गुरुः इत्यभिप्रायः। एवम् अन्यत्रापि अस्माभिः द्रष्टुं शक्यम्। अतः अत्रापि न किञ्चिदस्ति इति अर्थः। गुरु इति अत्र कार्यमित्यस्य विशेषणं तस्मात् नपुंसके प्रयुक्तं। गुरु गुरु गुरुनी गुरूनि इति रूपाणि भवन्ति। तस्मात् न प्रयोजनान्तर प्रश्नावकाशः इति भावः। इदं मया प्राग्व्याख्यातम्। अन्यानपि अंशान् पश्यन्तु। यथा साक्षात् करणीयः इत्यत्र साक्षादित्युपपदं करणीयः इति डुकृञ्करणे इति धातोः अनीयर् प्रत्यये रूपं भवति। अनीयर् प्रत्यये करणीय इति रूपं भवति। इतोपि कापि जिज्ञासा वर्तते चेत् कक्षायां चर्चयितुं शक्यम्। अधुना अग्रिमं पद्यं गच्छेम। उदीर्णरागप्रतिरोधकं जनैरभीक्ष्णमक्षुण्णतयाति दुर्गमम् उपेयुषो मोक्षपथं मनस्विनस्त्वमग्रभूमिर्निरपाय संशया। पदच्छेदः उदीर्णरागप्रतिरोधकं जनैः अभीक्ष्णम् अक्षुण्णतया अतिदुर्गमम् उपेयुषः मोक्षपथं मनस्विनः त्वम् अग्रभूमिः निरपाय संशया। अधुना पुनः नारदः वदति मोक्षपथम् उपेयुषः मनस्विनः त्वं निरपाय संशया अग्रभूमिः। मोक्षपथम् उपेयुषः मनस्विनः मोक्षमार्गं प्राप्तस्य उपेयिवान् प्राप्तवान् इत्यर्थः। एवञ्च मोक्षमार्गं प्राप्तस्य मुमुक्षोः कः मोक्षमार्गं कः प्राप्नोति यस्य मोक्षे इच्छा वर्तते सः मोक्षमार्गं प्राप्नोति। एवञ्च मोक्षपथम् उपेयुषः मुमुक्षोः इति वक्तुं शक्यते। नो चेत् मोक्षमार्गं प्राप्तस्य मनस्विनः धीरस्य। तत्र मोक्षमार्गं प्राप्तः कीदृशः भवेत् सः मनस्वी धीरः भवेत्। सः मनः
यस्य मनः कंट्रोल्ड भवति, विकारान् न प्राप्नोति, कामक्रोधादीन् विकारान् न प्राप्नोति, तथा भूतः मनस्वी धीरः इत्यर्थः। एवञ्च मोक्षपथं मोक्षमार्गं प्राप्तस्य मनस्विनः धीरस्य त्वम् अग्रभूमिः त्वं प्राप्यस्थानं। तन्नाम मुमुक्षुः मोक्षम् इच्छुः इदानीं कश्चित् मार्गं प्राप्नोति चेत् मार्गं किमर्थं प्राप्नोति? किमपि लक्ष्यं प्राप्तुं। यदि कश्चन मार्गम् आगच्छति तर्हि तस्य किञ्चित् लक्ष्यमस्ति इत्यर्थः। सः मार्गः तदीयं लक्ष्यं प्रापयति। तर्हि मोक्षमार्गस्य मोक्षः इति यः मार्गः वर्तते, मोक्षस्य मार्गः यः वर्तते, तस्य मोक्षस्य यः मार्गः तस्य लक्ष्यं किं? मोक्षः। तत् कुत्र वर्तते? भवति एव वर्तते। तन्नाम मोक्षमार्गं प्राप्तवान् तन्न कुत्र प्राप्तवान् मोक्षं प्राप्नोति इति चेत् भवन्तं यः प्राप्नोति, त्वां यः प्राप्नोति सः मुक्तः भवति इत्यर्थः। सः मोक्षं प्राप्तवान् इत्यर्थः। एवञ्च मोक्षपथम् उपेयुषः मनस्विनः त्वम् अग्रभूमिः प्राप्यस्थानम्। अग्रं नाम प्राप्यं, भूमिः नाम स्थानम्। एवञ्च कदा कश्चित् मनुष्यः मुक्तः, कदा कश्चित् जन्तुः जीवः मुक्तः इति भवति यदा सः त्वां प्राप्नोति तदा सः मुक्तः इति उच्यते खलु। तमेव विदित्वा अतिमृत्युमेति नान्यः पन्था विद्यते अयनाय इति श्रुतेः। तमेव विदित्वा, तं यदा ज्ञातवान् भवति तदानीं सः अतिमृत्युमेति, पुनरपि जननं पुनरपि मरणम् इति तस्मात् संसारचक्रात् अतिगतः भवति इत्यभिप्रायः। एवञ्च नान्यः पन्था विद्यते अयनाय, अन्यः कोऽपि मार्गः अयनस्य न वर्तते इत्यर्थः। एवञ्च अत्र अभिप्रायः तथा वर्तते। मोक्षपथम् उपेयुषः मनस्विनः त्वम् अग्रभूमिः। सापि अग्रभूमिः कीदृशी? निरपाय संश्रया। निरपायः संशयः यस्याः, तत्र अन्यानि लक्ष्यानि अथवा अन्यानि गम्यानि यानि सन्ति तेषां गम्यस्थानानाम् अपायः वर्तते। अपायः नाम अपगमनम्, इण् गतौ इति आय, इण् गतौ इति धातुः। तन्नाम विच्छेदः। अपायः नाम विच्छेदः, वियोगः इत्यर्थः। अपगच्छति, दूरीभवति इत्यर्थः। तन्नाम अन्यानि यानि लक्ष्यानि सन्ति, यथा इदानीं मुमुक्षोः मोक्षः लक्ष्यः, तदेव स्वर्गकामस्य स्वर्गः लक्ष्यम्। एवं खलु। स्वर्गं प्राप्तुं कानिचन कर्माणि क्रियन्ते, ज्योतिष्ठोमयागः क्रियते, एवं कानिचन कर्माणि स्वर्गप्राप्त्यर्थं क्रियन्ते। स्वर्गः इति यत् लक्ष्यं वर्तते तल्लक्ष्यं पुण्यस्य व्यये सति, पुण्ये व्ययिते सति तस्मात् लक्ष्यात् सः जीवः च्युतः भवति। परन्तु एवम् अन्यद् यत्किञ्चित् भवतु तत्सर्वमपि यल्लक्ष्यं लौकिकानि यानि लक्ष्यानि सन्ति तेषां सर्वेषामपि अपायः वर्तते। अपायः नाम वियोगः वर्तते। परन्तु इदं मोक्षरूपं यल्लक्ष्यं वर्तते, मोक्षरूपं यत् प्राप्यस्थानं वर्तते, इदं निरपायसंशयं, तन्नाम अपायरहितं प्राप्यस्थानं। संशयः नाम प्राप्तिः। एवञ्च निरपायः नाम पुनरावृत्तिरहितः संशयः। तत्र यः प्राप्तवान् भवति, भवन्तं यः प्राप्तवान् भवति, सः न पुनरावर्तते, न स पुनरावर्तते इति श्रुतेः इति यथोक्तं। पुनरपि जननं पुनरपि मरणम् इति यत् संसारचक्रं वर्तते तत्र सः नागच्छति। यः भवन्तं प्राप्तवान् भवति सः संसारचक्रात् मुक्तः भवति। सः अस्मिन् संसारचक्रे पुनरपि न प्रविशति। अतः भवन्तं प्राप्तस्य अपायः नास्ति, पुनः ततः वियोगो नास्ति इत्यभिप्रायः। मोक्षपथम् उपेयुषः मनस्विनः त्वं निरपायसंशया अग्रभूमिः। अधुना अयं मोक्षपथः कीदृशः इति विवृणोति पूर्वार्धेन।
उदीर्णरागप्रतिरोधकं मोक्षपथमित्यस्य विशेषणम्। जनैः अभीक्ष्णम् अक्षुण्णतया अतिदुर्गमम् इति विशेषणद्वयं दत्तं मोक्षपथमित्यस्य। प्रथमं विशेषणम् उदीर्णरागप्रतिरोधकम्। अयं मोक्षपथः न तथा सुलभः न तथा सुप्रापः। किमर्थम्? उदीर्णः उद्रिक्तः स्टिम्युलेटेड् इत्युच्यते खलु। उद्रिक्तः अतिशयं प्राप्तः यः रागः रागः रक्तिः अनुरागः इत्युच्यते खलु। विषयाभिलाषः रागः नाम कामः विषयाभिलाषः। एवञ्च उद्रिक्तः विषयाभिलाषः एव प्रतिरोधकः उदीर्णरागप्रतिरोधकम्। उदीर्णश्चासौ रागश्च उदीर्णरागः उदीर्णरागः प्रतिरोधकः यस्मिन् तत् सः उदीर्णरागप्रतिरोधकः। प्रतिरोधकः नाम प्रतिबन्धकः। मोक्षपथस्य कामः सर्वदापि उदीर्णः उद्रिक्तः अस्माकं कामः विषयाभिलाषः। कामः सर्वविधोऽपि कामः न प्रतिबन्धकः। विषयेषु कामः विषयाः नाम पञ्चेन्द्रियाणां पञ्चविषयाः भवन्ति खलु। तेषु विषयेषु अभिलाषः यत् रागः नाम विषयाभिलाषः। एवञ्च विषयाभिलाषः यः वर्तते उदीर्णः विषयाभिलाषः यः वर्तते सः एव प्रतिबन्धकः भवति मोक्षमार्गस्य। एवञ्च सर्वदापि अस्मासु एकैकविधोऽपि विषयाभिलाषः पञ्चापि विषयाः ये सन्ति तेषु अभिलाषः प्रतिक्षणं जायते। प्रतिक्षणं किञ्चित् मधुरं श्रोतव्यं, किञ्चित् स्वादिष्टं खादनीयम्, किञ्चित् सुन्दरं द्रष्टव्यम् इति विषयाभिलाषः सर्वदापि तिष्ठति। सः उदीर्णः भवति, सः उद्रिक्तः भवति। अयं मोक्षमार्गं प्रतिबध्नाति। एवं खलु रागः मोक्षस्य परिपन्थी वर्तते। अतः अयमेव प्रतिबन्धकः भवति। तस्मात् विषयाभिलाषात् बहिरागमनं दुश्शकमित्यर्थः। तर्हि कथम् एतत् इतोपि पुनः कीदृशः एषः मोक्षपथः इति चेत् जनैः लोकैः अभीक्ष्णं पुनः पुनः अक्षुण्णतया अयं मार्गः जनैः अक्षुण्णः न क्षुण्णः अक्षुण्णः अनभ्यस्तः। क्षुण्णः नाम अभ्यस्तः। तन्नाम यत् यस्मिन् पादनिधानं पादस्थापनं क्रियते सः मार्गः क्षुण्णः। यः मार्गः जनानां पादन्यासेन सर्वदा एतत् सिद्धः भवति सः क्षुण्णः मार्गः इत्युच्यते। अक्षुण्णः मार्गः नाम यस्मिन् मार्गे जनानां सञ्चारः नास्ति, जनैः इदं सञ्चारः एव न कृतः, तादृशः मार्गः अक्षुण्णः इत्युच्यते। अत्र तावत् अनभ्यस्तः इति वक्तव्यं। न क्षुण्णः अक्षुण्णः न अभ्यस्तः अनभ्यस्तः। जनैः अयं मार्गः न अभ्यस्तः, अतः अयं मार्गः अतिदुर्गमः। इदानीं मार्गाः कथं निर्मिताः भवन्ति? अस्माकं सञ्चारेणैव मार्गाः निर्मिताः भवन्ति खलु। पशूनां सञ्चारेण मनुष्याणां सञ्चारेण मार्गाः निर्मिताः भवन्ति। मार्गः कदा सुगमः भवति? बहूनां जनानां सञ्चारः येन मार्गेण भवति तदानीं सः मार्गः सुगमः भवति। यदा तावत् यस्मिन् मार्गे कोऽपि सञ्चारं न कृतवान् भवति सः मार्गरूपं प्राप्तः न भवति। तत्र अन्यत् सर्वं गुल्मादिकं वृक्षादिकं सर्वं भवति। तदानीं तद्गमनं दुश्शकं भवति। एवञ्च अयं तादृशः मार्गः दुर्गमः भवति। एवञ्च यः मार्गः अभ्यस्तः भवति सः सुगमः। यः जनैः पुनः पुनः अभ्यस्तः न भवति, पुनः पुनः गतः कृतसञ्चारः न भवति, सः मार्गः दुर्गमः भवति। अत्रापि मोक्षरूपः मार्गः अतिदुर्गमः। किमर्थम्? अत्र प्राप्ताभ्यासाः अत्यन्तं विरलाः। जनैः पुनः पुनः अस्मिन् मार्गे सञ्चारः मोक्षमार्गे सञ्चारः न कृतः। केवलं केचन एव मोक्षमार्गे कृतसञ्चारः, मोक्षमार्गे कृतप्रयाणः। तस्मात् अयं मार्गः अत्यन्तं दुर्गमः, दुःखेन गन्तुं योग्यः। नाम यस्मिन् मार्गे बहवः जनाः गताः भवन्ति तदानीं तेषाम् अनुभवः, तेषाम् एतत् सर्वं प्राप्य सः मार्गः अस्माकं सुगमः भवति। अत्र तावत् अयं मार्गः अत्यन्तं दुर्गमः। किमर्थमिति चेत् जनैः अनभ्यस्तत्वात्।
एवञ्च उदीर्णरागप्रतिरोधकं जनैः अभीक्ष्णम् अक्षुण्णतया अतिदुर्गमं मोक्षपथम् उपेयुषः मनस्विनः त्वं निरपायसंशया अग्रभूमिः इति अन्वयः। पुनरपि अर्थसहितमन्वयं कथयामि। उदीर्णरागप्रतिरोधकम्, उद्रिक्तः रागः एव यस्य प्रतिबन्धकः, यस्मिन् प्रतिबन्धकः अथवा यस्मिन् मार्गे उद्रिक्तः रागः, उद्रिक्तः विषयाभिलाषः एव प्रतिबन्धकः, तं जनैः लोकैः अभीक्ष्णं पुनः पुनः अक्षुण्णतया अनभ्यस्ततया अतिदुर्गमम् अत्यन्तं दुःखेन गन्तुं योग्यं मोक्षपथं मोक्षस्य मार्गम् उपेयुषः प्राप्तवतः मनस्विनः धीरस्य त्वं निरपाय संशय, त्वं भवान् निरपाय संशय, पुनरावृत्तिरहितः संशयः यस्याः, यस्याः संशयः पुनरावृत्तिरहितः, यस्याः आश्रयः पुनरावृत्तिरहितः, तथा भूता अग्रभूमिः प्राप्यं स्थानम् इत्यर्थः। पुनरपि कथयामि अपेक्षितं चेत्, उदीर्णरागप्रतिरोधकं यस्मिन् उद्रिक्तः विषयाभिलाषः एव प्रतिबन्धकः, तथा भूतं जनैः लोकैः अभीक्ष्णं पुनः पुनः अक्षुण्णतया अनभ्यस्ततया प्रतिरोधकम् अतिदुर्गमम् अत्यन्तं दुःखेन गन्तुं योग्यं मोक्षपथं मोक्षमार्गम् उपेयुषः प्राप्तस्य मनस्विनः धीरस्य त्वं निरपाय संशया अग्रभूमिः, त्वं पुनरावृत्तिरहितः आश्रयः यस्य, तथा भूता अग्रभूमिः प्राप्य स्थानम्। अधुना अत्र कश्चन विशेषो वर्तते, अत्र कश्चन विशेषः वर्तते। प्रतिरोधकशब्दस्य द्वौ अर्थौ, प्रतिरोधकः इत्यस्य एकः प्रतिबन्धकः इत्यर्थः, अपरः पाटच्चरः, पाटच्चरो नाम चोरः, पाटच्चरः चोरः इत्यर्थः, द्वौ अर्थौ विद्येते। एवं मोक्षपथः मोक्षमार्गः इत्यस्य द्वौ अर्थौ, एकः अपवर्गमार्गः, मोक्षः नाम अपवर्गः, तस्य मार्गः, मोक्षस्य पन्थाः मोक्षपथः, अपवर्गस्य मार्गः। द्वितीयः मोक्षपथः इत्यस्य कान्तार उपेयुषः वनम् इत्यपि अर्थो वर्तते। मोक्षपथशब्दस्य वनम् इत्यर्थोऽपि वर्तते, कान्तारः इत्यर्थोऽपि वर्तते। एवं त्वं निरपाय संशया अग्रभूमिः, तत्र अग्रभूमिः इत्यस्य प्राप्यस्थानम् इत्यर्थः। एवञ्च एवं त्रयः शब्दाः व्यर्थकाः, तेन कः अर्थः प्राप्तः भवति पश्यन्तु। मोक्षपथम् उपेयुषः, वनं कान्तारं प्राप्तस्य मनस्विनः, मनस्वी इत्यस्य कः अर्थः? एकः पूर्वं मया उक्तः धीरः, यस्य सुदृढं मनः वर्तते तथा भूतः, यस्य विकाररहितं मनः वर्तते तथा भूतः। अपरः प्रशस्तं मनः यस्य वर्तते सः, अयम् अत्यन्तं कोमलः। पश्यन्तु, मनः अस्य अस्ति इति मनस्वी। कीदृशं मनः तद्वयं स्वीकर्तुं शक्नुमः। पूर्वस्मिन् पक्षे किं स्वीकृतम् अस्माभिः? विकाररहितं मनः यस्य सः मनस्वी, धीरः इत्यर्थः स्वीकृतः। अत्र तावत् कोमलं मनः यस्य, मालिन्यरहितं कश्मलरहितं मनः यस्य सः मनस्वी, प्रशस्तमनाः सुमनाः, तस्य सुमनसः। एवञ्च मोक्षपथं प्राप्तस्य, काननमार्गं प्राप्तस्य मनस्विनः सुमनसः। इदानीं काननमार्गः काननं कीदृशं? काननमार्गः इत्यपि न, मोक्षपथशब्दस्य कान्तारः इत्येवर्थः, काननम् इत्यर्थः। तत् काननं कीदृशम्? उदीर्णरागप्रतिरोधकम्। उदीर्णरागः प्रतिरोधकशब्दस्य पाटच्चरः इत्यर्थः, चोरः इत्यर्थः।
उद्रिक्तरागः उद्रिक्तः उदीर्णः रागः यस्य सः उदीर्णरागः उदीर्णरागः प्रतिरोधकः प्रतिरोधकः नाम पाठच्चरः उदीर्णरागाः पाठ यस्मिन् कान्तारे के भवन्ति गूण्डास् भवन्ति खलु तन्नाम एते बैण्डिट्स् इति उच्यन्ते खलु दस्यवः वनेषु ते लुण्ठन्ति तन्नाम ये तत्र वनेषु सञ्चारं ये कुर्वन्ति तान् आवृत्य सर्वं लुण्ठन्ति मारयितुमपि सिद्धाः भवन्ति एवञ्च तथा भूताः पाठच्चराः ते उदीर्णरागाः उद्रिक्तः विषयाभिलाषः भवति धनं वा धनेन प्राप्तुं शक्याः ये विषयाः वर्तन्ते तेषाम् आसक्तिर्भवति तस्मात् उदीर्णरागाः प्रतिरोधकाः पाठच्चराः यस्मिन् एवञ्च यस्मिन् कानने उदीर्णरागाः पाठच्चराः अतिशयित वाञ्छाः अतिशयितकामाः दस्यवः वर्तन्ते तथा भूतम् पुनः जनैः अभीक्ष्णम् अक्षुण्णतया अतिदुर्गमं कान्तारं कीदृशं भवति वनं कीदृशं भवति घोरवनं गहनवनं कीदृशं भवति तत्र गन्तुमेव न शक्यते किमर्थं तत्र जनैः तत्र गतं न भवति खलु जना प्रागुक्तं मया जनानां पशूनां वा पुनः पुनः गमनेन कश्चन मार्गः निर्मितः भवति जनैः पुनः पुनः न गतम् इति कृत्वा अतिदुर्गमः भवति सः मार्गः यद्वा दुर्गमं भवति गहनवनम् एवञ्च उदीर्णरागप्रतिरोधकं जनैः अभीक्ष्णम् अक्षुण्णतया अतिदुर्गमं मोक्षपथं कान्तारम् उपेयुषः प्राप्तस्य मनस्विनः त्वं निरपाय संशया अग्रभूमिः त्वं इदं स्थानं लक्ष्यं स्थानं गम्यं स्थानम् एवञ्च मल्लिनाथः किं वदति पश्यन्तु यथा कस्यचित् कुतश्चित् सङ्कटान् निर्गतस्य केनचित् कान्तारेण गतस्य किञ्चित् निर्बाधस्थानप्राप्तिः अभयाय कल्पते तथा त्वमपि मुमुक्षोः इति ध्वनिः अत्र वस्तुतः शब्दशक्तिमूलध्वनिः इत्युच्यते प्रकृतः अर्थः कः मोक्षपथं प्राप्तवतः मनस्विनः धीरस्य त्वं निरपाय त्वम् अग्रभूमिः त्वं प्राप्यं स्थानम् अत्र प्रतिरोधकं मोक्षपथं अक्षुण्णतया अतिदुर्गमम् एतेषां शब्दानां विषयेण एतेषां शब्दानां व्यर्थकत्वात् अन्योपि अर्थः कश्चित् प्रतीतः भवति एवं अप्रकृतः कश्चित् अर्थः प्रतीतः भवति किमर्थं कविः एतानेव शब्दान् प्रयुक्तवान् अस्ति कञ्चिदर्थं ध्वनयितुं कः सः अर्थः यथा कान्तारं प्राप्तः कश्चन जनः कीदृशं कान्तारं यस्मिन् कान्तारे उदीर्णरागाः पाठच्चराः भवन्ति यच्च वनम् जनैः पुनः पुनः अगततया अतिदुर्गमं तादृशं वनं प्राप्तस्य कस्यचित् मनुष्यस्य किञ्चित् निर्बाधस्थानप्राप्तिः निर्बाधस्थानम् अग्रभूमिप्राप्तिः अग्रभूमिः नाम आलम्बनभूमिः यस्यां भूमि आलम्बनस्थानं यस्मिन् स्थाने कापि भीतिर्न भवति निरपाय संशय तत्रापि निरपाय अपायरहितं तत् स्थानम् एवञ्च अपायरहितं स्थानम् अभयाय कल्पते तथा त्वत्प्राप्तिः मुमुक्षोः अपि मोक्षपथं प्राप्तस्य कस्यचित् मोक्षपथं प्राप्तस्य मुमुक्षोः कस्यचित् भवतः प्राप्तिः अभयाय कल्पते अत्र ध्वनिः वर्तते एवञ्च प्रकृतः अर्थः अयमुक्तः मोक्षपथं प्रविष्टस्य अथवा मुमुक्षोः त्वम् अग्रभूमिः इति अत्र अभिप्रायः कः यथा एतैः शब्दैः कः अर्थः ध्वन्यते शब्दशक्तिमूलः ध्वनिः इत्युच्यते कः अर्थः ध्वन्यते यथा कान्तारं कस्यचित् मनुष्यस्य निर्बाधस्थानप्राप्तिः अभयाय कल्पते तद्वत् मोक्षपथं प्रविष्टस्य अथवा मोक्षपथं प्रविष्टस्य एवं प्राप्तस्य अथवा मुमुक्षोः कस्यचित् मनुष्यस्य भवत्प्राप्तिः अभयाय कल्पते इति
अर्थः ध्वनितः भवति। इदं सादृश्यम् अत्र नो यथा तथा इति यद्मया उक्तम् इदम् अयमर्थः ध्वनितः वर्तते, वाचा नोक्तं सादृश्यं। तत्र तत्तत् शब्दस्य द्व्यर्थकत्वात् अयमर्थः द्योतितः भवति। शब्दशक्तिमूलः ध्वनिः इति कथ्यते। एवं भवतु। अधुना पद्यं व्याख्यातम्। एतद् व्याख्यानं भवन्तः स्वयं पठन्तु। यदि कोऽपि संशयः स्यात् तर्हि कक्षायां द्रक्ष्यामः।